नमो नमः। मणिका संस्कृत अभ्यास पुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। पूर्वम् अस्माभिः तुमुन् प्रत्ययः पठितः, स्मरन्ति खलु? अधुना 17 अभ्यासस्य द्वितीये भागे त्वा प्रत्ययं पठामः। अत्र कतिचन वाक्यानि सन्ति, पश्यामः। रामः दशरथं नत्वा वनं गच्छति। बालकः स्नात्वा विद्यालयं गच्छति। राहुलः पुस्तकं क्रीत्वा पठति। बालिका कथां श्रुत्वा निद्राति। अत्र रेखाङ्कितपदानि कानि सन्ति इति वदन्तु। नत्वा, स्नात्वा, क्रीत्वा, श्रुत्वा इति। पश्यन्तु, अत्र सर्वत्र अन्ते त्वा त्वा इति श्रूयते। अर्थात् अत्र सर्वत्र अन्ते त्वा इति प्रत्ययः वर्तते। अतः एतानि पदानि त्वान्तपदानि। त्वा इति प्रत्ययः धातोः भवति, यथा श्रु इति धातुः वर्तते। तस्मात् त्वा प्रत्यये कृते श्रुत्वा इति क्त्वान्तं रूपम्। एवमेव नी धातोः त्वा प्रत्यये कृते नीत्वा इति भवति। भू धातोः त्वा प्रत्यये कृते भूत्वा इति भवति। सावधानेन पश्यन्तु। ज्ञात्वा, नीत्वा, भूत्वा, कृत्वा इत्यादीनि क्त्वान्तपदानि सन्ति। यद्यपि प्रत्ययः वर्तते त्वा इति, परन्तु ज्ञात्वा, नीत्वा, भूत्वा, कृत्वा इत्यादिषु केवलं त्वा त्वा इत्येव श्रूयते। त्वा इति न श्रूयते। अर्थात् प्रयोगेषु त्वा इत्येव भवति, क इति अंशः न भवति। स्पष्टं खलु? त्वा प्रत्ययः कस्मिन्नर्थे भवति इति जानन्ति वा? यदा द्वयोः क्रिययोः कर्ता एकः एव भवति, तदा पूर्वं क्रियमाणायाः क्रियायाः त्वा प्रत्ययः भवति। यथा रामः दशरथं नत्वा वनं गच्छति। एतदेव वाक्यं वाक्यद्वये लिखामः चेत् रामः दशरथं नमति, सः वनं गच्छति इति भवति। अत्र नमति, गच्छति इति क्रियाद्वयं वर्तते। द्वयोः अपि क्रिययोः कर्ता रामः एव। तत्र पूर्वक्रिया वर्तते नमति इति। अतः तस्याः त्वा प्रत्ययः भवति। नं, त्वा, नत्वा। द्वितीयं वाक्यं। बालकः स्नात्वा विद्यालयं गच्छति। बालकः स्नाति। बालकः विद्यालयं गच्छति इति वाक्यद्वयं भवति। अत्र स्नाति, गच्छति इति क्रियाद्वयं वर्तते। क्रियाद्वयस्यापि कर्ता बालकः एव। पूर्वक्रिया वर्तते स्नाति इति। स्नानं करोति, अनन्तरं विद्यालयं गच्छति। पूर्वं स्नानक्रिया सम्पन्ना, तदनन्तरं गमनक्रिया। अतः स्नाधातोः त्वा प्रत्ययः भवति। स्नात्वा इति भवति। तृतीयं वाक्यं। राहुलः पुस्तकं क्रीत्वा पठति। राहुलः पुस्तकं क्रीणाति। राहुलः पुस्तकं पठति इति वाक्यद्वयं भवति। अत्र क्रीणाति, पठति इति क्रियाद्वयं वर्तते। अत्र क्रयणक्रियायाः पठनक्रियायाः च कर्ता राहुलः एव। सः प्रथमं पुस्तकं क्रीणाति, तदनन्तरं पुस्तकं पठति। अतः
अत्र क्रीधातोः त्वा प्रत्ययः भवति, क्रीत्वा इति भवति। चतुर्थं वाक्यम्, बालिका कथां श्रुत्वा निद्राति। अत्र वाक्यद्वयं कथं भवति इति पश्यामः। बालिका कथां शृणोति, बालिका निद्राति इति वाक्यद्वयं भवति। अत्र प्रथमं बालिका शृणोति, अनन्तरं निद्राति। बालिका कथां शृणोति, निद्राति च, एवं खलु। अतः श्रुधातोः क्त्वा प्रत्ययः भवति। अधुना पश्यन्तु, माता रोटिकां पचति, अहं रोटिकां खादामि। अत्र क्रियाद्वयं वर्तते, पचति, खादति इति। पूर्वं पाकक्रिया सम्पन्ना, अनन्तरमेव खादनक्रिया। तर्हि पूर्वक्रियायाः त्वा प्रत्ययः भवति वा? न भवति। किमर्थं न भवति? अत्र क्रियाद्वयं वर्तते। पूर्वम् एका क्रिया, तदनन्तरम् अन्या क्रिया वर्तते। तथापि त्वा प्रत्ययः किमर्थं न भवति? पश्यन्तु, त्वा प्रत्ययः कदा भवति? यदा एकः एव कर्ता क्रियाद्वयं करोति। तत्र पूर्वं क्रियमाणायाः क्रियायाः त्वा प्रत्ययः भवति। अत्र क्रियाद्वयम् अस्ति, परन्तु क्रियाद्वयस्य कर्ता एकः न। अतः अत्र त्वा प्रत्ययः अपि न भवति। यत्र एकः एव कर्ता क्रियाद्वयं करोति, तत्र पूर्वं क्रियमाणायाः क्रियायाः त्वा प्रत्ययः भवति। हिन्दीभाषायां करके इत्यर्थे त्वा प्रत्ययः भवति। अधुना अन्यानि वाक्यानि पश्यामः। छात्रः खेलित्वा पाठशालां गच्छति। अत्र त्वान्तं किम्? खेलित्वा इति। खेल् इत्वा। गोविन्दः फलं खादित्वा जलं पिबति। अत्र त्वान्तं किं वर्तते? खादित्वा इति। खाद् इत्वा। चित्रा पत्रं लिखित्वा पितरं प्रेषयति। अत्र त्वान्तशब्दः कः वर्तते? लिखित्वा इति। लिख इत्वा। कृष्णः वार्तापत्रिकां पठित्वा वार्ताः जानाति। अस्मिन् वाक्ये त्वान्तशब्दः कः? पठित्वा इति। पठ इत्वा। खेलित्वा, खादित्वा, लिखित्वा, पठित्वा। अत्र सर्वत्र इत्वा इत्वा इति दृश्यते। एवमेव हसित्वा, धावित्वा, मिलित्वा इत्यादिषु अपि इत्वा इति दृश्यते। एतानि अपि वाक्यानि पश्यन्तु। रामः सीतां वने त्यक्त्वा अयोध्याम् अगच्छत्। अत्र त्वान्तपदं किम्? त्यक्त्वा। माता ओदनं पक्त्वा शाकं निर्माति। अत्र किं वर्तते क्त्वान्तं पदम्? पक्त्वा। वानरं दृष्ट्वा सर्वे धावन्ति। अत्र कः क्त्वान्तशब्दः वर्तते? दृष्ट्वा। एषः विश्वविद्यालयं प्रातः गत्वा अधुनैव आगच्छति। अत्र विद्यमानं त्वान्तपदं वदन्तु। आम्, गत्वा इति। सः ह्यः फलं क्रीत्वा अद्य खादति। अत्र कः क्त्वान्तशब्दः? क्रीत्वा। अत्र पश्यन्तु, त्यक्त्वा, पक्त्वा, दृष्ट्वा, गत्वा, क्रीत्वा इति सर्वत्र त्वा इति वर्तते। मध्ये इ नास्ति। एवमेव चित्वा,
भूत्वा ज्ञात्वा शक्त्वा इत्यादीनि खेलित्वा खादित्वा लिखित्वा पठित्वा इत्यादिषु इत्वा इति श्रूयते। अत्र ध्यातव्यः अंशः एषः अस्ति। केषाञ्चन धातूनां त्वापरे मध्ये इ भवति, केषाञ्चन धातूनां न भवति इति स्पष्टं खलु? अधः त्वान्तपदानि सन्ति। तेषाम् अनुशीलनेन अर्थं ज्ञात्वा प्रश्ननिर्माणं कुर्वन्तु। प्रथमं वर्तते सिंहं दृष्ट्वा बालः त्रस्यति। सिंह को देखकर बालक डरता है। अस्य प्रश्नः एवं भवति, कं दृष्ट्वा बालः त्रस्यति? द्वितीयं, व्याधः जालं क्षिप्त्वा कपोतान् गृहीष्यति। अत्र कथं भवति प्रश्नः? व्याधः कं क्षिप्त्वा कपोतान् गृहीष्यति? तृतीयं, काश्मीरं गत्वा वयं प्राकृतिकं सौन्दर्यं द्रक्ष्यामः। भवन्तः वदन्तु, अस्य कथं भवति प्रश्नः? आम्, कुत्र गत्वा वयं प्राकृतिकं सौन्दर्यं द्रक्ष्यामः इति। शोभनं। चतुर्थं, मनीषः आलस्यं त्यक्त्वा स्वाध्यायपरः अस्ति। मनीषः कं त्यक्त्वा स्वाध्यायपरः अस्ति इति भवति खलु अस्य प्रश्नः? साधु। पञ्चमं, छात्रः नत्वा गुरुं प्रणमति। छात्रः कथं गुरुं प्रणमति? अधुना अत्र वाक्यद्वयं वर्तते। तत्र पूर्वक्रियापदस्य त्वा प्रत्ययान्तम् उपयुज्य एकं वाक्यं विरचयामः। प्रथमं, सुरेशः गच्छति, सः फलानि आनयति। अत्र सुरेशः गच्छति इत्येकं वाक्यम्, सः फलानि आनयति इति अपरं वाक्यम्। सुरेशः एव गच्छति, सुरेशः एव फलानि आनयति। अतः कर्ता एकः एव वर्तते। गच्छति इति एका क्रिया, आनयति इति अपरा क्रिया। तत्र पूर्वक्रिया वर्तते गच्छति इति। तस्य त्वा प्रत्यये गत्वा इति भवति। द्वितीयवाक्ये विद्यमानः सः इति शब्दः न भवति। अधुना वाक्यम् एवं भवति, सुरेशः गत्वा फलानि आनयति इति। द्वितीयं, कमला धावति, कन्दुकं गृह्णाति। अत्र पश्यन्तु, कमला धावति, कमला कन्दुकं गृह्णाति। पूर्वक्रिया वर्तते धावति इति। अस्य त्वान्तरूपं भवति धावित्वा इति। अधुना वाक्यम् एवं भवति, कमला धावित्वा कन्दुकं गृह्णाति। तृतीयम्, उषा खादति, सा भ्रमति। अत्र वदन्तु, पूर्वक्रिया का इति? आम्, खादति इति प्रथमा क्रिया। अतः एतस्याः त्वान्तं रूपं भवति खादित्वा इति। अधुना वाक्यम् एवं भवति, उषा खादित्वा भ्रमति। चतुर्थं, मयूरः नृत्यति, सः वृक्षे विश्राम्यति। मयूरः एकः एव नृत्यति, विश्राम्यति च। अतः अत्र कर्ता एकः एव, परन्तु क्रियाद्वयं वर्तते। पूर्वक्रियापदं नृत्यति इति अस्ति, तस्य त्वान्तं रूपं भवति नर्तित्वा इति। अधुना वाक्यम् एवं भवति, मयूरः नर्तित्वा वृक्षे विश्राम्यति। पञ्चमं, महिला
हास्यकथां शृणोति सा उच्चैः हसति। अत्र किं वर्तते प्रथमक्रियापदम्? शृणोति इति प्रथमक्रियापदम् अस्ति। एतस्य त्वान्तं रूपं किं भवति? समीचीनं, श्रुत्वा इति। अधुना वाक्यं कथं भवति? महिला हास्यकथां श्रुत्वा उच्चैः हसति इति वाक्यं भवति। अधुना भवन्तः एषु वाक्येषु त्वान्तप्रत्ययान् वदन्तु। सिंहः गर्जित्वा गुहायां प्रविशति। अस्मिन् वाक्ये त्वान्तं पदं किम् अस्ति? गर्जित्वा इति। सम्यक्। भगवन्तं सेवित्वा भक्तः मुक्तिं प्राप्नोति। अत्र वदन्तु, कः त्वान्तशब्दः वर्तते? सेवित्वा इति। सीता मातरं पृष्ट्वा भिक्षुकाय धनं ददाति। अत्र किं वर्तते त्वान्तं पदं? पृष्ट्वा इति। साधूक्तम्। वाल्मीकिः रामायणं रचयित्वा प्रसिद्धिं प्रापत्। अत्र कः वर्तते त्वान्तशब्दः? रचयित्वा इति। साधु। त्वाप्रत्ययान्तः शब्दः अव्ययं भवति। कतिचन त्वान्तरूपाणि पठामः। ज्ञा इति धातोः ज्ञा त्वा ज्ञात्वा इति त्वान्तं रूपं भवति। एवमेव नी धातोः नी त्वा नीत्वा, पा धातोः पा त्वा पीत्वा, वच् धातोः वच् त्वा उक्त्वा, लभ धातोः लभ त्वा लब्ध्वा, मन् धातोः मन् त्वा मत्वा, भुज धातोः भुज त्वा भुक्त्वा, लिख धातोः लिख इ त्वा लिखित्वा, बुध धातोः बुध इ त्वा बोधित्वा, मिल धातोः मिल इ त्वा मिलित्वा इति रूपाणि भवन्ति। एतावता भवद्भिः पठिताः अंशाः। प्रयोगेषु त्वा इत्येव भवति, क इत्यंशः न भवति। यथा पठित्वा, गत्वा, करके इत्यर्थे त्वा प्रत्ययः भवति। यथा अहं भुक्त्वा पठामि, मैं भोजन करके पढ़ता हूँ। केषाञ्चन धातूनां त्वा प्रत्यये परे इ भवति, केषाञ्चन धातूनां न भवति इति। यथा पठित्वा, गत्वा। त्वा प्रत्ययान्तः शब्दः अव्ययं भवति। एतावता 17 अभ्यासस्य द्वितीयः भागः समाप्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।